नमो नमः। हिमसंस्कृतवार्तायां भवतां सर्वेषां स्वागतम्। अहमस्मि कमलशर्मा। सम्प्रति मुख्यवार्ताः श्रूयन्ताम्। नेपालदेशे के.पी. शर्मा ओली चतुर्थवारं प्रधानमन्त्रीपदस्य शपथं गृहीतवान्। राष्ट्रपतिभवनस्य मुख्यभवने शीतलनिवासे राष्ट्रपतिः रामचन्द्रपौडेलः तस्मै पदस्य गोपनीयतायाः च शपथं दत्तवान्। राष्ट्रपतिः रामचन्द्रपौडेलः 21 नवनियुक्तानां मन्त्रिणां शपथं कृतवान्। प्रधानमन्त्री नरेन्द्रमोदी तस्मै शुभकामनाः दत्तवान्। विदेशमन्त्री डॉक्टर सुब्रह्मण्यम जयशंकरः आरजू राणा देव्वा इत्यस्य नेपालस्य विदेशमन्त्री भवितुम् अभिनन्दनं कृतवान्। स्वसन्देशे डॉक्टर जयशंकरः अवदत् यत् भारत-नेपालयोः बहुपक्षीयचिन्तनं वर्धनार्थं सः तेन सह कार्यं कर्तुम् उत्सुकः अस्ति। एकस्मिन् दिने 11 लक्षं वृक्षारोपणं कृत्वा नूतनम् अभिलेखं निर्मितम् इन्दौरनगरे। अस्मिन् अवसरे केन्द्रीयगृहमन्त्री अमितशाह अपि उपस्थितः आसीत्। हिमाचलप्रदेश राज्यविद्यालय शिक्षापुरस्कारार्थम् आवेदनप्रक्रिया 16 जुलाईतः आरभ्यते। 30 जुलाईपर्यन्तं जिला उपनिदेशकस्य माध्यमेन आवेदनं कर्तुं शक्यते। सामान्यवर्गस्य तथा जनजातीय कठिनक्षेत्रस्य 24 शिक्षकाः पुरस्कारैः सम्मानिताः भविष्यन्ति। हिमाचलप्रदेश विश्वविद्यालयेन नूतनसत्रे मुख्यमंत्री सुखाश्रय योजनां छात्रावासेषु कार्यान्वितुम् अधिसूचना प्रसारिता। अस्मिन् विषये हिमाचल विश्वविद्यालयस्य कुलसचिवेन अधिसूचना प्रसारिता। अर्जेण्टीनादेशः कोलम्बियादेशं 1-0 इति अन्तरेण पराजित्य द्वितीयवारं क्रमशः कोपा अमेरिका चैम्पियनशिप् विजितवान्। इति वार्ताः। अधिकविस्ताराय अस्माकम् अन्तर्जालपुटसङ्केतं himsanskrit.com इति पश्यन्तु। धन्यवादः। जयतु संस्कृतं, जयतु भारतम्।